आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्तितस्त्वं जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने तत्रोद्वृत्तेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुबहितो वर्तिता हेत्वमेव सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोत्थते दुर्निवारा चित्तं तावत् गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्ति शरणमिति भवान् हंसरूपी न्यगादीत् सन्धिश्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च सान्दा बहुविधगतय कृष्ण तेभ्यो भवेयुः त्वं चाचख्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्य खलु विषयजुषां सम्मतः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशस्य चाशाः सर्वास्यु सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्या नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोर्भक्त्यैवाक्रम्यमाणै पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मतक्वेन्द्रियाणाम् चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्धेत् कथं वा किमु बहुतपसा विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जन सततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयं समदनुसुखबद्धासनो नासिकाग्रन्यस्ताक्ष पूरकाद्यैर्जित पवनपथश्चित्तपद्मं त्ववाञ्जम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधर श्यामलं कोमलाङ्गम् आनीलक्ष्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्गं सुबाहुं मृदुलसदुदरं काञ्चनचायचेलं चारुस्निग्धोरुमम्बोरुह ललितपदं भावयेऽहं भवन्दम् सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमिति मुहुर्तारयन्नीश चित्तं तत्राप्येकत्र युञ्जे वदन सरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेद परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वध्यानयोगे सति पुनरनिमाद्यष्ट संसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पदेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपदे पाहि मां सर्वतापात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।